चच्छत्त्वारिमशं संभाषणम् मम पतिः भोः अश्विनी पाकः सिद्धः किं भोः अद्य जलमेव नासीत् भवत्याः मम अद्य पाककार्यमेव नास्ति अद्य वयम् विवाहं गच्छामः किन्तु मम पतिः

अतः अहं चिंतितवती एशा संगीत कक्ष्याम गच्छति इति अश्विनी अद्य प्रातः काले एव कोऽपि भवत्या सह सम्भाषणम् करोति स्म खलु कः सः अद्य प्रातः अहम् अन्येन केनापि सह सम्भाषणम् न कृतवती एव तदस्तु भवत्या दृष्टः सः कथमस्ति सः उन्नतः उपनेत्रधारी श्वेतः पतिः भोः एवं वा दूरात् अहम् अन्यः कोऽपि नूतनः इति चिन्तितवती